ॐ पया कृते पया जेबै केना ओतऽ जेबै केना राज्यस्य पर्वत नामस्य अद्यश्री द्वितीय प्रहरार्ध विष्णुपदे श्री श्वेत बाराह कल्पे हवामहे प्रियपतिवं हवामहे निधिनां त्वा निधिपतिवं हवाहं जानि गर्भद मात्वं त्वमसे जासे गर्भदं ॐ भूर्भुवः स्वः श्री गणेशाय नमः। ॐ सरस्वती ॐ गणेशाय ॐ गणेशाय ॐ अम्बे अम्बिके अम्बिके अम्बालिके अम्बालिके नमो पक्षो अस्ते अत्वा छन्दा यस्यागं यशस्वं नमः सामे भवतु तन्मुनं दिव्यं यज्ञाय यज्ञं उत्सं दीक्षस्य सफा सुवर्णो असि गौरत्वं गच्छ स्वाहा पते पते। घंटी पे घंटी पर चिल्लिया घंटी बजाओ मामा के घंटी ओम ओम भगवान विष्णु भगवान ओम भगवते श्री विष्णवे नमः। भगवते श्री विष्णवे नमः। ओम भगवते श्री विष्णवे अक्षतों में जल दो। अक्षत में देने चाहिए। वो में देने चाहिए। बिना जल के अक्षत देने चाहिए। हाँ इमं विष्णु भगवते श्री विष्णवे नमः। एतानि पुष्पाणि श्री भगवते विष्णवे नमः। पुष्पाणि भगवते श्री विष्णवे नमः। एतानि पुष्पाणि श्री भगवते विष्णवे कल्पो ज्वलांगं परसम्रे राधे हस्तम प्रसन्नं पद्मासीनं समन्तात् अस्तुतं ममर्गणे व्याघ्री कीर्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभय हरणं पंचभक्तं त्रिनेत्रं इदं ध्यान पुष्पं नर्मदेश्वर साम शिवाय श्री गौरी शंकराय भगवान के। हां जल दिया। ओम ओम सहस्र शिखा पुरुषा सहस्राक्ष सहस्रपाद सौभूमिध्वं सर्वतः कृत्वा चतिष्ठ दशांगुलम ओम भूर्भुवः स्वः नर्मदेश्वर शिवाय ओम नर्मदेश्वर शिवाय गौरी शंकराभ्यां नमः। ओम इदं ओम श्री पादुर्भय उदयित पुरुषः पादोस्यः भगवत् पुनः ततो विपंग व्यक्रामत शासनन शनैवे ततो विराट जायत विराजो उदयित पुरुषः पादोस्यः भगवत् पुनः ततो विपंग व्यक्रामत शासनन शनैवे गौरी शंकरो अर्घं समर्पयामि। फिर डाल दीजिए। ओम ओम ततो विराट जायत राजो अधिपुरुषः स्वजातो अत्यरिच्यत पश्चाद्भून् मथो पुरः पंचनाद्य सरस्वती पंचधा स्वदेशे भक्परे इदं पंचामृत स्नान्यं नर्मदेश्वर साम शिवाय श्री गौरी शंकराभ्यां नमः। फोटो जैसे वीडियो में दीप में लगा श्री तक्षकाय नमः। श्री त्रिपुराय नमः। निरपति गंगावामहे वसो मम आहं जानि गर्भमात्मं त्वमसि जनरेटर कहीं चले खाने पड़ते हैं। फोन करो आवृता सहस्रामृतस्य सप्तद्वै दिव्या पूर्वैखं पन्था मनुराजसुन्धिरासः अन्वाकालोभ्यं तेषां सहस्रास्ते तेषां च देवं गृहे दुपस्याश्च तथैन्यदेवी पुण्यपुरां ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसं तनी बेसी कर भरबै कनिको ढिला नहीं होय के छै, कनिको कम होय तुरंत दऽ दू। नहीं उठे लाख ले पूजा नहीं करते। हमर फोन वीडियो कॉल सदातो आचार्य चादा पश्चात नहीं लाइन के तस्मात् सर्वभूत संवेदं प्रेखदाज्यं पाशुस्तन्ते पायज नारायण्यागामस्तजे तस्मात् अस्मादज्ञात सर्वभूतानि च सामानि। तस्मात् जाता अदावः तं यज्ञं बर्हिषि प्रोक्तं पुरखं जातमग्रतः तेन देव अजन्त साध्यायिकयास्तदेवत पुरखं पुरखं पशुं दुपद्याति तन्मे मनस्य देवस्वामाजा ओम शर्म दक्षन्तु वसन्तु बाबू नादुस्यान्तायसूयाम्यसेनामरुतः परेम्यघाणां दुचिद्योगमन्मतः देखागुं अजसाम्यपर्जमाना तां गोमृताममम् अर्वात्रेभ्य यथेभ्यन्येभ्यो जानासि एयत्रेभ्यजानाश्च सपन्नाश्च कुमाराश्च विश्वेखं इव तन्न इन्द्रो बृहस्पतिर्मन्दस्य सर्वं यच्छतु विवस्वतः सर्व गच्छन्तु सर्वनान्ते ब्रह्मणां गच्छदाय निमिते सोमस्याम्य राजा निमितेन अनुभस्तानुः गुरोर्ध्वन्यजीरोऽन्य वरुणस्योस्तेन विष्णोतो दन्तहेतुवमेयथा ये स्वं जगताभिर्पश्येन्मनीषिणा कच्चन वित्तस्य हनो तदावित्य सर्वविन्द तेन भक्ते तराणे विश्वास्य तदयं ज्योतिर्मितदास्ते शुद्धः दृश्यमावासेन्यरोचनं तत्सुन्दस्य देवर्पणं तन्मां मज्जानं कर्तु वेदं ततः कन्दभारन्ददेहयोः कङ्गन्तः सदर्तिशान्यजलानां च तस्मिन् वरुणस्याभिचक्षे तेनां पतये नमः नाय विज्ञानिनां पतये नमो नमो विखङ्गिने कुपोद्भायस्तेनां पतये नमो नमो निचेरणे परिचार आयाम्यानां पतये नमो नमो वञ्चते परिवञ्चते तदायूनां पतये नमो नमो निखङ्गने खादीमते तस्कराणां पतये नमो नमः सकादे सकायीनाभ्यो अयिकाभ्यम्। शक्कर है। ओम नमः शंकराय च मयोहवाय च नमः शंकराय च भास्कराय च ओम नमस्काराय च बहुत होय दिन पंडित ओम नमस्ते ब्रह्मण्ये नमस्ते रात में गेल ना। ओम नमो हिरण्यवावे श्रीरामकृष्णाय नमः ओम नमो देवे पंचराय अष्टाय पते नमः नम शंकरास्नान्यम नम जस्वरसाम शिवाय श्री गौरी शंकराभ्याम नमः। गंगा जल गंगा जल गंगा जल लाओ बताओ। जय मंगलनी में यहाँ रगड़ पूजा सोम दिन के होइ छै। ओम गंगा च गमना शिवा नर्मदा सरस्वती तापी पवित्री राज अभ्यास नाता प्रसिद्धि गंगा सागर नर्मदा हाँ हाँ Thank you. मर्दमान खोलिए सोमस्य राजंपते ननु मृतस्यास्य पूर्वारो वरुणास्ते इदं कुमान्तं हाँ खोल दिया। ओम मानस कोटे करे मानो आयुषे मानो विश्वता अच्युता विश्वतो मुखो विश्वमोता दयिता विश्वतामस्य सम्बाहो ध्यान धावां तस्मा ते विद्यां सुगंधित तैलम आवाज देवताभ्यो नमः सत्यभ्यो देवेभ्यो नमः। तू अपना ले हम लोग चंदनम दिव्यं गंधाभ्यं मुखहरं लेपनं रसश्रेष्ठ सिद्ध्यर्थं सद्विष्टां लेपनं ओम नंदेश्वर शांत शिवाय गौरीशंकराभ्यां नमः। समोचा नहीं देते छे आगू में देते। हां समस्त भगवते माला ले ओम ओम इमे जगैतानि अक्षतान् इदमक्षतान् एतानि अक्षतान् ओम नंदेश्वर स्वामी शिवाय श्री एतानि पुष्पाणि ओम ओम बेलपत्र सबटा दैए देबै ना। हां एतानि बेलपत्राणि ओम ओम शिवो भव पदाभ्यां मामि जस्यां मंगलं माज्ञावा बनाओ ना खड़ा मा च वनस्पते एतानि पत्राणि नंदेश्वर स्वामी शिवाय माला माला है माला है इलियन महादेव की। हां यही माला रहे पुरानी। ओम माल्यानि सुगंधिनि मालत्यानि वैप्रभु इदं माल्यम ओम नमः शिवाय। अलग छै सबके छै सबके। भगवती के गुलाब फूल वाला दियन आराम से स्लिप नहीं करना। और नंदेश्वर एकटा भगवान झपा गेल छथिन सब। शिवाय नाव देवता गोना नहीं करियो। कथी दियो एक है सुगंधित धूपा नर्देश्वर शाम शिवाय श्री गौरी शंकराभ्याम नमः। जेतै छै जल ओम चंद्रमा हंसोदातस चक्षु सूर्यो अदात्म श्रोत्र वायुश्च प्राणश्च मुखात् अग्निर् जायत एक प्रज्वलित दीपः नंदेश्वर शाम शिवाय श्री गौरी शंकराभ्याम नमः। और तांबूलम नर्मदेश्वर शाम शिवाय गौरी शंकराभ्याम नमः। गर्भ समम वर्तमादे भूतस्य जातः पतिरेकः आसीत् सदं दधारः पृथिवीं द्यामुतेखं तस्मै देवाय हविषा बधिर्महे इदं दक्षिणारूपेण द्रव्यं नंदेश्वर शाम शिवाय श्री गौरी शंकराभ्याम नमः। नंदेश्वर शाम शिवाय श्री गौरी शंकराभ्याम नमः। पेशा आदमी आइए चले यो हम सब बन दिया कि रक्षाबंधन आरती करियो ना, आरती करियो ना, माइक दो दियो, माइक निकाल के दियो ना आरती के। देवता सहित नंदेश्वर शाम शिवाय श्री गौरी शंकराभ्याम नमः।